श्रीमद्भगवद्गीता ॐ अस्य श्रीभगवद्गीता मालामन्त्रस्य भगवान् वेदव्यासऋषिः अनुष्टुप्छन्दः श्रीकृष्णः परमात्मा देवता अशोच्यानन्यशोचस्त्वं प्रज्ञावादांश्च भाषसे इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुजः इति कीलकं श्रीकृष्णप्रीत्यर्थे पाठे विनियोगः ध्यानम् ॐ पाराशल्यवजः सरोजममलं गीतार्थगन्धोत्कडं नानाख्यानकेसरं हरिगधा सम्बोधना बोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयात् भारदपङ्कजं कलिमल श्रेयसे, ॐ पार्थाय प्रतिबोधितां भगवदा नारायणेन स्वयं व्यासेन ग्रथिदां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अम्ब त्वामनुसन्धधामि भगवद्गीते भवद्वेषिणी ॐ नमोऽस्तु देव्यासविशालबुद्धे फुल्लारविन्दाय दपत्रनेत्रा येन त्वया तैलपूर्णा। प्रज्वालितो ज्ञानमयः प्रदीपः ॐ प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृददुहे नमः ॐ सर्वोपनिषदो गावो दोक्ता गोपालनन्दनः पार्थो वत्स सुक्ता दुग्धं गीतामृतं महद ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् ॐ भीष्मद्रोणतडा जयद्रथजला गान्धारनीलोबला शल्यग्राहवदी कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामा मा अश्वत्थामा अश्वत्था दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् ॐ यं ब्रह्म वरुणेन्द्ररुद्रमरुदस्तुन्यैस्तवै वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति योगिनो यस्यान्दं न विदुःसुरासुरगणा देवाय तस्मै नमः करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्दं वडस्य पत्रस्य पुडेशयानं बालं मुकुन्दं मनसा स्मरामि हरि ओं तत्सद् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः ॐ श्रीकृष्णाय परस्मै ब्रह्मणे नमः ॐ नमो भगवते वासुदेवाय श्रीमद्भगवद्गीता प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वद सञ्जया सञ्जय उवाच दृष्ट्वा दुः पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैदां पाण्डुपुत्राणां आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमदा अत्र शूरामहेश्वासा भीमार्जुनसमायुधी युयुधानो विराडश्च ध्रुपदश्च महारथः हृष्टकेतुश्चेगिता नः काशिराजश्च वीर्यवान् भुरुजुत्कुन्दिभोजश्च नरपुङ्गवः युधामन्युश्च विक्रान्दा उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टा ये बोधदिजोत्तमा नायकाः मम सैन्यस्य सज्ञार्थं तान् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिं जयः अश्वत्थामा विगर्णश्च सौमदत्तिर् तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नाना नानाशस्त नानाशस्त्रप्रहरणा सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं भी पर्याप्तं त्युतमे बलं भीमाभिरक्षितम् भी अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुवृत्तः पितामहाः सिंहनादं विनुद्योच्चै शङ्खं दध्मौ प्रतापवान् तद शङ्खाश्च भेर्यश्च पणवानकगोमुखाः सह सशब्दस्तुमुलोभवद सशब्दस्तु मुलोऽभवद् तदश्वेते हयैर्युक्ते महदिस्यन्देनिस्थितौ माधवाः पाण्डवाश्चैव दिव्यौ शङ्घौ हृषीकेशो देवदत्तं पौण्ड्रं महाशङ्घं भीमकर्मा आनन्दविजयं राजा कुन्दीपुत्रो युधिष्ठिरः नखुलस्सहदेवश्च सुघोषमणिपुष्पगौ काश्यश्च परमेश्वास शिखण्डी च महारथः दृष्टद्युप्नो विराडश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेया सर्वशः पृथिवीपदे सौभद्रश्च महाबाहु शङ्खान् दधमुः पृथक् पृथक् सघोषोत्थार्थराष्ट्राणां हृदया नि व्यदारयत नभश्च पृथिवीं चैव तुमुलोऽव्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपित्वजः प्रवृत्ते शस्त्रसम्वादे धनुरुद्यम्य पाण्डवः तदावाक्यं तदा वाक्यम् इदमाहमहीपदे अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्छुदा यावदेवानिरीक्षेहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् ऋणसमुद्यमे योत्स्यमानानवेक्षेऽहम् ययेदेत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषी केशो गुढा केशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैदान् समवेतान् कुरून्निति तत्रा पश्यत् स्थिता पार्थस्थितान् पार्थः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखिंस्त श्वशुरान् सुहृदैश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्देय सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विशीदन्निदमब्रवीत् अर्जुनौ वाचा दृष्ट्वेवम् दृष्ट्वे मम स्वजनं कृष्णा युयुत्सं समुपस्थितं सीदन्दी मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्ढीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते दे न च शक्नो च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्दा किं भोगैर्जीवितेन वा येषामर्थे नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणास्त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास्तथैवाचा पितामहा मातुलश्शुराः पौत्रा स्यालस्सम्बन्धिनस्तदा एदान्नहन्तुमिच्छामि क्रदोपि मधुसूदना अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्यर्तराष्ट्राजनार्दना पापमेवाश्रयेदस्मान् हत्वयिदानातदायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येदेन पश्यन्ती लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पादकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितं कुलक्षयकृतं दोषं प्रपश्यत्भिर्जनार्दना कुलक्षये प्रणश्यन्ती कुलधर्माः सनादनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युदः अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायदेवर्णसङ्गरः सङ्गरो नरकायैव कुलघ्नानां कुलस्य च पतन्तिपितरो ह्येषां लुप्तपिण्डो ദോഷൈരേതൈകുലജാ വർണസങ്കരകാരകൈ ഉത്സാദ്യന്തിധർമാർമാതന്നുലധർമാണോ മനുഷ്യം ജനർദന മരകേ നിയതം വാസോശ്രുമാ അഹോ ബതമഹാപം कर्तुं व्यवसिदा वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यदाः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्यस्तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा सङ्घे रथोपस्ता उपाविशद विसृज्य सचरं चापं शोकसंविघ्नमानसः हरि तत्सद इति श्रीमहाभारते शतसाहस् संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः ते ॐ जय भगवद्गीते कमलविहारिणी सुन्दरसुपुनीते ॐ जै भगवद्गीते तत्व कामासक्तिहरा तत्त्वज्ञानविकासिनी विद्या ब्रह्मपरा ॐ जै भगवद्गीते निश्चलभक्तिविधायिनी निरुमलमलहारी शरणरहस्यप्रदायिनी सविधिसुखकारी ॐ जय भगवद्गीते रागद्वेषविदारिणी कारिणि मोद सदा भवभयहारिणि तारिणी परमानन्दप्रदा ॐ जै भगवद्गीते आसुरभावविनाशिनी नाशिनि तमरजनी दैवी सद्गुणदायिनी हरिरसिका सजनी ॐ जै भगवद्गीते समदात्यागशिखावनि हरिमुखकी शास्त्र सकलशास्त्रकी स्वामिनी श्रुतियों कीराणि ॐ जय भगवद्गीते माद्र कृपा की जय हरिपदप्रेमदान् कपिनौ कलिजे लिजे जय भगवद्गीते ॐ जय भगवद्गीते हरिः कमलविहारिणी सुन्दर सुपुनीदे ॐ जय भगवद्गीते ஓம் ஜெய் பகவ கீதே ஸ்ரீ கீதா ஜெய் மங்களா ॐ ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि स्वस्ति प्रजाभ्यपरिपालयन्तां न्यायेण मार्गेण महीं गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्छ्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शां दिश्शां दिश्शान्तिः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वायुगमिवबन्धनात् मृत्योर्मुक्षीयमामृदाद ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुगमिवबन्धनात् मृत्योर्मुक्षीयमामृदाद् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुगमिव बन्धनात् मृत्योर्मुक्षीयमामृताद् असतो मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योर्मा अमृदं गमया आविराविर्मये शम्भो शिव शिवा शिव शिवा शिव शिवा नारायणा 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 नमः पार्वतीपदये हर हर ॐ श्री की जय जानकीनाथस्मरणं जय जय राम राम या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी ായണി നമോസ്തു സൃഷ്ടിസ്ഥിതിവിനാ ശക്തിഭൂതേ സനാതേ ഗുണാശ്രേ ഗുണമയേ നാരായണി നമോസ്തു ശരണാഗത ദീനർത്ത പരിത്രണപരാണേ സർവർത്തി ഹരെ ദീ നായണി നമോസ്തുപം വിനാശിന് ആനന്ദഘനമൂർത്തേ कृष्णभक्तिप्रदायिन्ये मातस्तुभ्यं नमो नमः शान्ति शान्ति शान्तिः गुरुकडाक्षं सम्पूर्णम्